श्रीवत्साङ्कमुदारकौस्तुभधरम् पीताम्बरं सुन्दरम्। गोपीनां नयनोत्पलार्चिततनुं गोगोपसङ्घावृतं गोविन्दं कळवेणुवादनपरं दिव्याङ्गभूषं भजे। श्रीपति श्रीनिधिः श्रीमान् मापतिः प्रतिराजः वृन्दपतिः कुलग्रामी भामि ब्रह्म सनातनः। रेवती रमणो राम चञ्चलाश्चरुलोचनः रामायण शरीरोऽयं रामि राम श्रियपतिः। सर्वरः सर्वरी सर्वः सर्वत्र शुभदायकः राधा राधयिता राधि राधा चित्त प्रमोदकः। राधा राति सुखोपेतो राधा मोहन तत्परः राधा वशी करो राधा हृदयाम्बुज षट्पदः। राधालिङ्गन।